प्यारे विद्यार्थियों, जैसा कि आप सभी जानते हैं कि हम यहाँ एकादश कक्षा के संस्कृत पाठ्य पुस्तक से एक एक पाठ्य विषय का आलोचना कर रहे हैं। प्रस्तुत पाठ कन्नड़ भाषा के प्रख्यात साहित्यकार मास्ती वेंकटेश अयंगार विरचित सुबर्ण शीर्षक के उपन्यास के संस्कृत अनुवाद से संकलित किया गया है। इसके अनुवादक होना वेंकटेश शर्मा है। इस उपन्यास का नायक सुबर्ण एक पौराणिक शास्त्री का पुत्र है। बचपन से ही उसकी संगीत में रुचि रही है। आगे चलकर वह महान संगीतकार बनता है। प्रस्तुत अंश में उसके बचपन की एक घटना वर्णित है। तो ये कार्यक्रम भाष्वती प्रथम भाग एकादश वर्गाय संस्कृतस्य पाठ्य पुस्तकम के अष्टम पाठ संगीतानुरागी सुबर्ण से ली गई है। इसे सरल भाषा में समझाने के लिए हमारे साथ उपस्थित हैं डॉक्टर गौतम महाराणा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। प्रियांश छात्राः नमो नमः। उपविशन्तु। भवन्तः जानन्ति भाषा इति पदस्य का अर्थः। भाष्यते इति भाषा या कथ्यते भाष्यते भाषणं क्रियते तर्हि भाषा यदि न भाष्यते तदा भाषा मृता भाषा इति जना चिन्तयन्ति। तथैव भारतवर्षे अनेकाः भाषाः सन्ति, अनेका कथिता भाषाः सन्ति, अनेका संविधान स्वीकृता भाषाः अपि सन्ति। तथैव दक्षिणभारते कन्नड़ भाषा इति एका भाषा अस्ति। सर्वे जानन्ति सर्वासां भाषाणां साहित्यमस्ति। साहित्यमिति पदस्य कः अर्थः। हितेन सह वर्तमानं सहितं सहितस्य भावं साहित्यं। तथा कन्नड़ भाषया यत् साहित्यमस्ति तत्र अनेके साहित्यिकाः सन्ति। तेषु साहित्यिकेषु मास्ती वेंकटेश अयंगारः इति कश्चन साहित्यिकः अस्ति। स एकम् उपन्यासं लिखितवान्। साहित्यिका नाटकं लिखन्ति, उपन्यासं लिखन्ति, गीतं लिखन्ति, काव्यं लिखन्ति, बहु किमपि साहित्यस्य अनेकानि रूपाणि सन्ति। साहित्यिकाः लिखन्ति, तेन भाषा जीवति। मास्ती वेंकटेश अयंगारः इति यः साहित्यिकः स एकम् उपन्यासं लिखितवान्। उपन्यासस्य नाम भवति सुवर्ण। उपन्यासस्य नाम किं? सुवर्ण। उपन्यासस्य नाम सुवर्णः। सुवर्ण उपन्यासस्य लेखकः भवति मास्ती वेंकटेश अयंगारः। स कन्नड़ भाषया लिखितवान्। सुवर्ण इति उपन्यासस्य नायकः भवति सुवर्ण। चरित्रस्य नाम भवति सुवर्ण। चरित्रस्य नाम्ना उपन्यासस्य नाम भवति सुवर्ण। कन्नड़ भाषया यः उपन्यासः लिखितः अस्ति तस्य उपन्यासस्य अनुवादं कृतवान् कश्चन भिन्न विद्वान्, यस्य नाम भवति होना वेंकटेश शर्मा। होना वेंकटेश शर्मा संस्कृत भाषया अस्य उपन्यासस्य अनुवादं कृतवान्। तस्मात् उपन्यासात् अस्माकं यः विषयः अस्ति संगीतानुरागी सुवर्ण इति स विषयः तस्मात् आनीतः इति वयं जानीमः। विषयस्य अयमेव सामान्य उपक्रमः। संगीतानुरागी इति पदस्य यदि व्याख्यानं कुर्मः, संगीते अनुरागः अस्ति यस्य स संगीतानुरागी। अर्थात संगीते श्रद्धा यस्य अस्ति, संगीते अनुरागः अस्ति यस्य स संगीतानुरागी बहुव्रीहि समासः भवति। बहुव्रीहि समास विषये जानन्ति। अन्य पद प्रधान बहुव्रीहि। यत्र संगीतस्य महत्त्वं नास्ति, अनुरागस्य महत्त्वं नास्ति। संगीते
यस्य अनुराग अस्ति स एव संगीतानुरागी सुवर्ण संगीतानुरागी सुवर्ण इति तत्र विषय अस्ति। तत्र नायकः अस्ति सुवर्ण, संगीते तस्य श्रद्धा। भवन्तः जानन्ति यस्य यत्र श्रद्धा भवति स तथैव आचरति। गीतं गायति कश्चन, गीते श्रद्धा अस्ति, यत्र उपविशति गीतं गायति, मार्गे गच्छति गीतं गायति, कक्षे उपविशति गीतं गायति, शय्यायां शयनं करोति गीतं गायति। तथैव यदि कश्चित् वाद्यकारः अस्ति, वाद्ये रुचिः अस्ति, स यत्र कुत्रापि उपविशति तत्र वाद्यं वादयति। वयं जानीमः अस्य वाद्ये रुचिः अस्ति, अनुरागः अस्ति। तथा सुवर्ण एतादृश आसीत्, सङ्गीते तस्य अनुरागः आसीत्। स इतस्ततः यत्र कुत्रापि गच्छति सङ्गीतं गायति स्म। एकदा राजभवनं गतवान्। कुत्र गतवान्? राजभवनं गतवान्। राजभवने गीतं गीतवान्। जनाः प्रशंसाम् अकुर्वन्। एषः सुवर्ण सम्यक् गीतं गायति, समीचीनः। सुवर्णस्य पिता कश्चित् पुराणशास्त्री। पुराणशास्त्री इति अस्य अर्थः भवति पुराणपण्डा, ये पुराणं पठन्ति, जनान् श्रावयन्ति, पुराणस्य व्याख्यानं कुर्वन्ति, पुराणविषये आलोचयन्ति, जनान् उद्बोधयन्ति। एतादृशाः जनाः पुराणशास्त्रिणः भवन्ति। तर्हि सुवर्णस्य पिता आसीत् पुराणशास्त्री। स यत्र यत्र गच्छति पुराणविषये प्रवचनं करोति, पुराणविषये वाचयति, कथयति, पुराणपाठं करोति। पुनः एकवारं पिता पुराणशास्त्री सुवर्णस्य पिता राजभवनम् अपि गतवान्। राजभवने अन्तःपुरस्थ स्त्रीजनानां समक्षम्, अन्तःपुर इत्युक्ते राजप्रासादस्य मध्ये एकं क्षेत्रमस्ति, निषिद्धाञ्चलं। तत्र सामान्याः जनाः न गच्छन्ति, अनुमतिं विना प्रवेशः नास्ति। तदेव अन्तःपुरमिति तस्मिन् समये वदन्ति स्म। इदानीं राजानः न सन्ति, अन्तःपुरमपि नास्ति। तस्मिन् समये प्राचीनकाले आसीत्। अतः पुराणशास्त्री अन्तःपुरं गत्वा ये स्त्रीजनाः सन्ति तत्र तेषां समक्षं नाम अक्नो समीपे पुराणपाठं कारयितुम् उपविष्टवान्। एषः सुवर्णः अपि पित्रा सह तत्र गतवान्, उपविष्टः। यदा पुराणपाठः भवति आदौ श्लोकपाठः क्रियते। अतः पिता पुराणशास्त्री सुवर्णं वदति, एकं श्लोकं गायतु। सुवर्णः एवं उपविशति, सम्यक् उपविशति, श्लोकं गायति। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। मम स्वरः तु समीचीनः नास्ति, परन्तु सुवर्ण अति सुन्दरभावेन तत्र श्लोकं गीतवान्। गीतं श्रुत्वा, श्लोकं श्रुत्वा तत्र ये स्त्रीजनाः उपस्थिताः आसन् ते अतीव आनन्दिताः। स्त्रीजनाः प्रशंसाम् अकुर्वन्, एषः समीचीनः, उत्तमः अस्ति, पुराणशास्त्रिणः पुत्रः सुवर्ण उत्तमः अस्ति, सम्यक् श्लोकं गायति। ततः परं तत्र सुवर्णस्य पिता पुराणपाठं कृतवान्, पुराणकथां कथितवान्, श्रावितवान् जनाः विमुग्धाः सञ्जाता। अन्यस्मिन् समये राजा तत्र आगतवान्। केन प्रकारेण पुराणपाठः भवति तद्विषये ज्ञातुं राजा तत्र शनैः आगतवान्। आगत्य दृष्टवान् पुराणशास्त्री किं करोति, पुराणपाठं करोति। ये था संगीतानुरागी सुवर्ण का पहला भाग। इसका दूसरा भाग देखने के लिए हम मिलते हैं अगले अध्याय में। तब तक के लिए आज्ञा लेते हैं। नमस्कार।